अरे अरे எப்படி வருது? கிளியரா வருதா? கிளியரா தானே இருக்கு. இங்க வந்து பாரு, இது கிளிச் ஆகுது. இந்த மாதிரி வரல. அதான் அதான் கேமராலயும் அந்த பிரச்சனை இருக்கான்னு எனக்கு தெரியல. இல்ல இல்லையா? சரி. सूर्यनारायणं वन्दे देवीं त्रिपुरसुन्दरीं गुरून् अधिगतार्थांश्च निरन्तरमहं भजे. श्रुत्यादि प्रमाणानि वा? प्रधान निधिरेव तज्जातम्. पूर्वं दर्शपूर्णमासाङ्गत्वं प्रयाजादीनाम् उक्तम्. அந்த ஃபேன் ஆஃப் பண்ணுவேண்ணா. அந்த சைடு அந்த சைடு दर्शपूर्णमासाङ्गत्वं प्रयाजादीनाम् उक्तम्. इदं क्लेशः अत्र क्लेशः नास्ति किल. दर्शपूर्णमासाङ्गत्वं दर्शपूर्णमासनिरूपितम् अङ्गं किं प्रयाज अनुयाज आद्यभागादि. दर्शपूर्णमासाङ्गत्वं प्रयाजादीनाम् उक्तं. तत्र अङ्गताबोधकप्रमाणानि श्रुतिलिङ्गवाक्यप्रकरण स्थानसमाख्याभेदेन षट्. अङ्गत्वं बोधयति इति अङ्गताबोधकम्. अङ्गताबोधकप्रमाणानि सन्ति. सरिया? प्रमाणम् इत्युक्ते किं? प्रमाकरणं. प्रयाजः दर्शपूर्णमासस्य अङ्गम् इत्यत्र किं प्रमाणं? केन प्रमाणेन प्रयाजः दर्शपूर्णमासाङ्गत्वम् इति ज्ञायते इति प्रश्नः. तत्र षट् प्रमाणानि सन्ति. श्रुतिः, लिङ्गं, वाक्यं, प्रकरणं, स्थानं, समाख्या. पश्यतु. होमः दधि. दधि होमस्य अङ्गम् इति ज्ञातव्यं किल. केन प्रमाणेन ज्ञायते इति प्रश्नः. प्रयाजयागः आग्नेययागस्य अङ्गम्. प्रयाजयागः याग एव अन्यस्य यागस्य द्रव्यम् अङ्गं भवति. यागस्य यागः एव अङ्गं भवति. तदपि भवति. कर्मणः कर्म अङ्गं भवति. तदपि भवति. तद् केन प्रमाणेन ज्ञायते? एवं रीत्या अङ्गत्वं ज्ञातुं द्वयोः पदार्थयोर्मध्ये परस्परम् अङ्गाङ्गिभावः ज्ञातव्यः. अङ्गाङ्गिभावज्ञानार्थं षट् प्रमाणानि सन्ति. कानि षट् प्रमाणानि? श्रुतिः, लिङ्गं, वाक्यं, प्रकरणं, स्थानं, समाख्या इति षट् प्रमाणानि सन्ति. तदेव अत्र उच्यते. तत्र अङ्गत्वबोधकप्रमाणानि श्रुतिलिङ्गवाक्यप्रकरणस्थानसमाख्याभेदेन षट् प्रमाणानि सन्ति इति अस्ति. அந்த சுவிட்சை கொஞ்சம் ஆன் பண்ண. षट् प्रमाणानि सन्ति. तत्र श्रुतिः इति प्रमाणं निरूप्यते. दध्ना जुहुयात् इत्यत्र दध्ना जुहुयात् इत्यत्र अग्निहोत्रवाक्यप्राप्तं होमं जुहुयात् इत्यनेन उद्दिश्य तत्करणत्वेन तृतीया श्रुत्या दधि विधीयते. पश्यतु. दध्ना जुहुयात् इति अस्ति विधिः. दध्ना इति तृतीया श्रुतिरस्ति किल. तृतीया विभक्तेः कः अर्थः? करणत्वम् अर्थः. एवं ज्ञायते किल. द्वितीया विभक्तेः कः अर्थः? चतुर्थी. एवं रीत्या अस्ति किल. तृतीया विभक्तेः करणत्वम् अर्थः. तर्हि दध्ना जुहुयात् इति वर्तते. तथा च तृतीयया विभक्त्या करणत्वं ज्ञायते. करणत्वं नाम साधनत्वं. यदुपयुज्य किञ्चित् क्रियते तत् करणं. यानेन आपणं गच्छति. यानं भवति गमनस्य करणम्. अवगतं किल. एवं रीत्या तृतीया श्रुत्या एव इदं ज्ञायते. तथा च दधि भवति करणं, होमस्य साधनम् अङ्गं भवति इति तृतीयया अग्निहोत्रवाक्यप्राप्तं होमः अग्निहोत्रं जुहोति इति वाक्येन प्राप्तः. अवगतं वा?
वचनद्वयमस्ति अग्निहोत्रं जुहोति इति एकं वचनं दध्ना जुहोति इति अपरं वचनं तर्हि अग्निहोत्रं जुहोति इति वचनेन किं प्राप्तं होमः अग्निहोत्रहोमः प्राप्तः तथा च अग्निहोत्रवचनप्राप्तं होमं जुहुयात् इत्यनेन उद्दिश्य तत्करणत्वेन अग्निहोत्रहोमकरणत्वेन तृतीया श्रुत्या दधि विधीयते इति श्रुत्या दध्नः अंगत्वं श्रुतिरूप अंगताबोधक प्रमाणेन श्रुतिरूप अंगताबोधक प्रमाणानि षट् प्रमाणानि वर्तन्ते इति इदानीं पठितं तत्र श्रुतिरूप अंगताबोधक प्रमाणेन दध्नः करणत्वं ज्ञायते अवगतं वा लिंगं द्वितीयम् अंगताबोधक प्रमाणं भवति लिंगं लिंगं नाम सामर्थ्यं तच्च द्विविधम् अर्थगतं शब्दगतं चेति सामर्थ्यं लिंगं नाम अंगताबोधक प्रमाणानां मध्ये श्रुतिलिंगवाक्यप्रकरण इति लिस्ट् कृतं षट् प्रमाणानि सन्ति तत्र लिंगं नाम किं लिंगं नाम सामर्थ्यं सामर्थ्यं द्विविधम् अर्थगतं सामर्थ्यं शब्दगतं सामर्थ्यं च आद्यं नाम अर्थगत सामर्थ्यं स्रुवेण अवद्यति अवदानं नाम किं ज्ञायते वा अवदानं चतुरवदानं द्विरवदानम् इत्यादिकं श्रुतमस्ति वा होमादिषु कुत्रचित् अधिकं द्रव्यमस्ति इति चिन्तयतु तत्सकाशात् किञ्चित् द्रव्यं स्वीकृत्य स्थाप्यते चेत् तत् अवदानम् इति शब्देन उच्यते किं पश्यतु आज्यं बृहत् पात्रे वर्तते लघुपात्रेण होमः कर्तव्यः तदानीं बृहत् पात्रस्य सकाशात् द्विवारं त्रिवारं वा यावद् विधानमस्ति विधिः यावदस्ति तावत् पृथक् कृत्य तत्र तावत् आज्यं बहु वर्तते ततः पृथक् कृत्य किञ्चित् अल्पं स्वीक्रियते किल इदं बृहतः द्रव्यस्य सकाशात् अल्पद्रव्यस्वीकरणम् अवदानम् इति शब्देन उच्यते अवगतं वा इदानीं स्रुवेण अवद्यति स्रुवम् इति लघु चमसविशेषः स्रुवम् इति किञ्चित् पात्रविशेषः भवति लघुपात्रं सृक् स्रुवम् इत्यादि स्मार्तकर्मसु अपि प्रसिद्धमेव भवन्तः कदाचित् कुत्रचित् गच्छन्ति चेत् पश्यतु आगमप्रयोगः भवद्भिः पठ्यते किल तत्र कुम्भाभिषेकादिषु यागशालादिकं भवति किल तत्र दर्वी सुक् स्रुवः इत्यादि अस्ति किल परिधिः इत्यादिम् अस्ति वा न वा तदेव तत्र स्रुवेण इत्युक्तौ स्रुवरूपेण पात्रेण स्रुवनामकेन पात्रेण अवद्यति इति विधिः इदानीं स्रुवेण कस्य अवदानं कर्तव्यम् इति न ज्ञायते स्रुवेण अवद्यति इत्युक्तौ स्रुवः अङ्गम् इति ज्ञातं कस्य अङ्गम् अवदानस्य इत्यपि ज्ञातम् अवदानस्य स्रुवः अङ्गं स्रुवेण अवद्यति इति अस्ति कस्य द्रव्यस्य अवदानार्थं स्रुवस्य अंगत्वम् इति प्रश्नः विशेषप्रश्नः भवति स्रुवः अवदानस्य अङ्गम् इति पर्यन्तम् अवगतं कस्य द्रव्यस्य अवदानार्थं स्रुवः अङ्गम् इति चेत् पुरोडाशः भवति पुरोडाशस्य अवदानं स्रुवेण कर्तुं शक्यते वा न शक्यते कुतः पुरोडाशः कठिनद्रव्यं भवति आज्य सान्नाय्यादि द्रवद्रव्यं भवति किल तद् स्रुवेण अवदानं कर्तुं शक्यते तस्य स्रुवेण अवदानं कर्तुं शक्यते इति वचनं नास्ति स्रुवस्य यत् सामर्थ्यं स्रुवः इति कश्चन लघुदर्वीविशेषः तस्य किं सामर्थ्यं वर्तते द्रवद्रव्यस्वीकरणे सामर्थ्यं वर्तते न तु कठिनद्रव्यस्वीकरणे अवगतं वा अतः सामर्थ्यवशात् द्रवद्रव्यावदानं प्रति स्रुवः अङ्गम् इति सामर्थ्यात् निर्णयः क्रियते इदं लिङ्गेन निर्णयः इति उच्यते अवगतं वा लिङ्गं नाम सामर्थ्यं तच्च द्विविधं पश्यतु आद्यं यथा स्रुवेण अवद्यति इति अवदानसामान्यशेषत्व अवगमेपि अवदानसामान्यं प्रति शेषत्वम् अङ्गत्वम् अवगम्यते इति अवगमेपि स्रुवस्य सामर्थ्यरूपात् लिङ्गात् आज्यसान्नाय्यादि द्रवद्रव्यस्य अवदानविशेष अङ्गत्वं सामान्यतया अवदानं प्रति अङ्गत्वं ज्ञातं चेदपि द्रवद्रव्य अवदानविशेष अङ्गत्वं
स्रुवस्य सामर्थ्येन निर्णीयते। स्रुवस्य द्रवद्रव्यावधाने एव सामर्थ्यमस्ति इति कृत्वा एवं निर्णयः क्रियते। अवगतं वा? तमिळ् भाषया वक्तव्यं वा? मास्तु वा? ओके, वक्तव्यं चेत् वदामि, तत्र अस्माकं मम क्लेशो नास्ति। भवताम् अभ्यासार्थं संस्कृते वदन्नस्मि। किं वक्तव्यं चेत् उच्यताम्। अनन्तरम् अर्थगतं शब्दगतम् इति लिङ्गद्वैविध्यं वर्तते। शब्दगतं लिङ्गम् इत्यत्र उदाहरणम् आरब्धम्। शब्दगतं लिङ्गम् अर्थप्रकाशनसामर्थ्यं। शब्दस्य कः स्वभावः? अर्थं बोधयति, तदेव सामर्थ्यं। शब्दस्य तत् सामर्थ्यं वर्तते। यथा अग्नये त्वा जुष्टं निर्वपामि इति मन्त्रः। अग्नये त्वा जुष्टं निर्वपामि इति मन्त्रः वर्तते। इदानीं निर्वपामि इति अस्ति किल? निर्वपामि अयं मन्त्रः कस्याः क्रियायाः अङ्गम् इति प्रश्नः क्रियते चेत् निर्वापक्रियायाः अङ्गम् इति झटिति वक्तुं। कुतः? मन्त्रे निर्वपामि इति अस्ति। अग्नये त्वा जुष्टं प्रोक्षामि इति एकः मन्त्रः। सः मन्त्रः कस्याः क्रियायाः अङ्गं? प्रोक्षणक्रियायाः। मन्त्रस्य अर्थप्रकाशनसामर्थ्यं वर्तते। अतः यः मन्त्रः यम् अर्थं प्रकाशयति तस्याः क्रियायाः सः मन्त्रः अङ्गम् इति निर्णयः क्रियते। शब्दगतं लिङ्गम् अर्थप्रकाशनसामर्थ्यं। यथा अग्नये त्वा जुष्टं निर्वपामि इति मन्त्रस्य निर्वापप्रकाशनसामर्थ्यरूपात् लिङ्गात् निर्वापाङ्गत्वम्। यस्य मन्त्रस्य यत्प्रकाशनसामर्थ्यं तस्य तदङ्गत्वम् इदमेव मया उक्तम्। प्रोक्षणमन्त्रस्य प्रोक्षणप्रकाशनसामर्थ्यम्, अतः प्रोक्षणं प्रति अङ्गत्वम् इति लिङ्गात् अङ्गत्वनिर्णयः क्रियते। न चेत् சொல்லு. ரஃப் நோட் வேணுமா உனக்கு? உன் பேர் என்ன? ஸ்ரீ குஹனா. சரி, அப்புறம் பதாந்தர சமபிவியாகாரः வாக்கியம். மூணாவது அங்கதாபோதக பிரமாணம். तृतीयम् अङ्गताबोधक प्रमाणं किं वाक्यम् इति। पदान्तर समभिव्याहारः। यथा इषेत्वा इति छिनत्ति, एकः मन्त्रः इषेत्वेति छिनत्ति इति अस्ति। अत्र छेदनाङ्गत्वेन, छेदनं प्रति अङ्गत्वेन इषेत्वा इति मन्त्रः वाक्येन विधीयते। मन्त्रः वाक्येन विधीयते। एकं यद्वा पश्यतु, इषेत्वा इति मन्त्रेण छिनत्ति इति अस्ति। तर्हि इति अस्ति किल, अतः पदान्तरसमभिव्याहारः अस्ति। छिनत्ति इति अनेन इषेत्वा इति मन्त्रेण च इति मन्त्रबोधकवचन एवं वचनं वर्तते, वाक्येन अङ्गत्वं ज्ञायते। यद्वा अन्यद् उदाहरणम् अग्नये जुष्टम् इत्यत्रैव अग्नये जुष्टम् इत्यादि पदानां निर्वपामि इत्यनेन एकवाक्यतापन्नत्वात् निर्वापाङ्गत्वं। तदपि अन्यत् पूर्व उदाहरणं वाक्यस्यापि उदाहरणं भवति इति एकं प्रदर्शयति। पश्यतु, निर्वपामि इति मन्त्रे यः शब्दः, सः शब्दः एव निर्वापं प्रति अङ्गम् इति अपि वक्तुं शक्यते किल। पूर्णः मन्त्रः निर्वापे अङ्गं वा निर्वपामि इति यत्र प्रकाशनं वर्तते सः तत्पदमेव निर्वापस्य अङ्गं वा निर्वापक्रियायाः इति चेत् अग्नये त्वा जुष्टं निर्वपामि इति अग्नये त्वा जुष्टम् इति त्रीणि अपि पदानि निर्वपामि इत्यनेन एकवाक्यतया श्रूयन्ते इति कृत्वा एकवाक्यत्वात् अग्नये त्वा जुष्टम् इति पदानामपि निर्वापक्रियायामेव अङ्गत्वम् उच्यते। कुतः? एकं वाक्यं तत् पृथक्कृत्य भेदः न कर्तव्यः इति। निर्वपामि इत्यनेन एकवाक्यतापन्नत्वात् निर्वापाङ्गत्वम् इति त्रीणि अङ्गताबोधकप्रमाणानि उक्तानि। चतुर्थम् अङ्गताबोधकप्रमाणं प्रकरणं। प्रकरणं नाम परस्पर आकाङ्क्षा। परस्पराकाङ्क्षा प्रकरणम् इति उच्यते। किम् इत्युक्तौ पश्यतु, दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति एकम्। अत्र दर्शपूर्णमासाभ्यां स्वर्गापूर्वं कुर्यात् इति अर्थः। दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यस्य कः अर्थः? दर्शपूर्णमासयागाभ्यां स्वर्गापूर्वं कर्तव्यम् इति अर्थः। तदानीं कथम् इति आकाङ्क्षा जायते। कथं दर्शपूर्णमासाभ्यां स्वर्गापूर्वं कर्तव्यम् इति। तथा
फलवद आग्नेयादि सन्निधौ आग्नेयादि यागाः दर्शपूर्णमास यागाः तेषां सन्निधौ समिधौ यजति तनूनपातं यजति आज्यभागौ यजति इत्यादिभिः प्रयाजादयः फलरहिताः श्रुताः। तत्र केचन प्रयाजादि यागाः फलरहिताः श्रुताः सन्ति। तेषां नाम प्रयाजादि यागानां फलं किम् इति न ज्ञायते। तेषां स्ववाक्येषु फल अश्रवणात् स्ववाक्ये फलं न श्रूयते। भवति प्रयोजन आकाङ्क्षा वर्तते किम् एतेषां प्रयोजनम् इति। एतेषां यागानां किं प्रयोजनम् इति अस्ति। ततश्च प्रयाजादीनां प्रयोजनाकाङ्क्षा वर्तते। दर्शपूर्णमासयोः कथं भावाकाङ्क्षा च वर्तते इति परस्पर आकाङ्क्षालक्षणेन परस्पराकाङ्क्षा दर्शपूर्णमासाभ्यां स्वर्गं भावयेत् कथम् इति आकाङ्क्षा प्रयाजादि कर्तव्यं किमर्थम् इति प्रयोजनाकाङ्क्षा। अवगतं वा? प्रयोजनाकाङ्क्षा एका प्रयाजादि कथं कर्तव्यम् इति आकाङ्क्षा दर्शपूर्णमासयोः। इदानीं नष्टाश्वदग्धरथन्यायेन परस्परं सम्बन्धः क्रियते। नष्टाश्वदग्धरथन्यायः नाम द्वौ राजानौ मिलित्वा युद्धं कुरुतः। मिलित्वा नाम अन्यः राजा शत्रुराजा तं मारयितुं द्वौ राजानौ मिलित्वा युद्धं कुरुतः इति चिन्तयामः। तदानीम् एकस्य राज्ञः अश्वाः नष्टाः, रथः सम्यगस्ति। अन्यस्य राज्ञः रथः दग्धः, अश्वाः समीचीनाः सन्ति। इदानीं द्वाभ्यां किं क्रियते? यस्य अश्वाः नष्टाः किन्तु रथः सम्यगस्ति तस्मिन् रथे एते अश्वाः योज्यन्ते। परस्पर आकाङ्क्षा, अस्य राज्ञः अश्वाकाङ्क्षा अस्य राज्ञः रथाकाङ्क्षा इति परस्पर योजनं क्रियते खलु आकाङ्क्षा। इदं नष्टाश्वदग्धरथन्यायः इति उच्यते। अवगतं वा? तद्वत् दर्शपूर्णमास यागेन स्वर्गः सम्पादनीयः कथम् इति आकाङ्क्षा। प्रयाजयागाः कर्तव्याः किमर्थम् इति आकाङ्क्षा। इदानीं द्वयोः योजनं कृत्वा दर्शपूर्णमासाभ्यां प्रयाजादिभिः उपकृत्य तर्हि प्रयाजादीनां दर्शपूर्णमासोपकारः भाव्यं साध्यम्। एवं रीत्या स्वर्गः सम्पादनीयः इति आकाङ्क्षा शान्ता भवति। उभयत्रापि आकाङ्क्षा शान्ता भवति। तदेव अत्र उच्यते। ततश्च प्रयाजादीनां प्रयोजनाकाङ्क्षायां दर्शपूर्णमासयोः कथं भावाकाङ्क्षायां परस्पर आकाङ्क्षालक्षणेन प्रकरणेन परस्पराकाङ्क्षा एव प्रकरणं तेन प्रयाजादीनां सर्वेषां दर्शपूर्णमासाङ्गत्वं निश्चीयते। दर्शपूर्णमासं प्रति अङ्गत्वम् एवं रीत्या निश्चीयते। इदं प्रकरणप्रमाणस्य उदाहरणम्। अनन्तरं स्थानं नाम सन्निधिः। सन्निधिः नाम एकस्मिन् प्रकरणे एव तदपि पठितं चेत् तत् तस्य अङ्गं भवति। दर्शपूर्णमासप्रकरणे किञ्चित् पठितं, दर्शपूर्णमासयागस्य अङ्गम् इति निर्णीयते। पश्यतु, यथा सान्नाय्यपात्रसन्निधौ, सान्नाय्यं नाम ऐन्द्रदधि ऐन्द्रपयो यागः अस्माभिः पठितः। सान्नाय्ययागः इति अस्ति। सान्नाय्यस्य कृते पात्राणि भवन्ति। तत् पात्रसन्निधौ कश्चन मन्त्रः पठितः, शुन्धध्वन्दैव्याय कर्मणे इति अस्ति। इदानीं शोधनमन्त्रः, अयं मन्त्रः कस्य शोधने उपयोक्तव्यः, कस्य शोधने अयं मन्त्रः अङ्गम् इति सान्नाय्यपात्रसन्निधौ पठितत्वात् सान्नाय्यपात्रप्रोक्षणस्य अयं मन्त्रः अङ्गम् इति निर्णयः क्रियते। इदं स्थानतः अङ्गत्वं ज्ञायते। अवगतं वा? श्रुति लिंग वाक्य प्रकरण स्थान इति पञ्चप्रमाणानि चिन्तितानि। अनन्तरं षष्ठं प्रमाणम् अङ्गत्वबोधकं प्रमाणम् अन्तिमं समाख्या। समाख्या नाम संज्ञा। समाख्या इत्युक्तौ संज्ञा, नाम इत्यर्थः। समाख्या यथा अध्वर्युकाण्डप्रतिपादिते कर्मजाते, अध्वर्युकाण्डम् इति कश्चन ग्रन्थस्य नाम। अध्वर्युकाण्डप्रतिपादिते तत्र बहूनि कर्माणि
विहितानि सन्ति। तत्र आध्वर्यवम् इति नाम अस्ति, आध्वर्यवकाण्डम्। इदानीम् अध्वर्युकाण्डे बहूनि कर्माणि उपदिष्टानि। एतेषां कर्मणां कः कर्ता, कर्तृत्वेन अङ्गं कः, कर्ता अपि प्रयोगस्य अङ्गमेव, कर्ता प्रयोगस्य अङ्गं। तर्हि कर्तृत्वेन कः अङ्गं भवति, यजमानः वा अध्वर्युः वा? बहवः ऋत्विजः भवन्ति, अध्वर्युः, होता, आग्नीध्रः, यजमानः, एवं रीत्या बहवः मिलित्वा खलु प्रयोगं चालयन्ति। तदानीं केन ऋत्विजा इमानि कर्माणि कर्तव्यानि इति शङ्का। तदानीम् आध्वर्यवकाण्डे कर्माणि विहितानि इति कृत्वा अध्वर्युः अङ्गं, तेषां कर्मणां कर्ता अध्वर्युः भवति इति निर्णयः क्रियते। अध्वर्युकाण्डप्रतिपादिते कर्मजाते आध्वर्यव इति समाख्यावशात् अध्वर्योः कर्तृत्वेन अङ्गत्वं। तथा अन्यत् ऐन्द्राग्नम् एकादशकपालं निर्वपेत् प्रजाकामः इत्यादिषु काम्येष्टि समाख्यातेषु ऐन्द्राग्नादि यागेषु। काम्येष्टि प्रकरणम् इति एकं प्रकरणम्। इष्टिः नाम यागः, काम्येष्टिः नाम कामनाविशेषार्थं यागाः विधीयन्ते। पुत्रकाम इष्टिः, पशुकामेष्टिः, एवं रीत्या बह्व्यः इष्टयः विहिताः। काम्येष्टि समाख्यातेषु ऐन्द्राग्नादि यागेषु, ऐन्द्राग्नादि बहवः यागाः विधीयन्ते। ऐन्द्राग्नादि यागेषु काम्येष्टि याज्यानुवाक्याकाण्डम् इति एकमन्यत्। पुरोनुवाक्या याज्या इति यागीयमन्त्राः, अवगतं वा? पुरोनुवाक्यामन्त्रः, याज्यामन्त्रः इत्यादि मन्त्राः सन्ति। तत्र काम्येष्टि याज्यानुवाक्या इति किञ्चित् प्रकरणं वर्तते। तत्र उभावामिन्द्राग्नि इत्यादि मन्त्राः भवन्ति। इत्यादीनां याज्यानुवाक्यात्वेन विनियोगः। नाम पश्यतु, ऐन्द्राग्नयागे इन्द्राग्निदेवताकमन्त्रः अङ्गम् इति एकैकस्य एकं क्रमेण नाम उपयुज्य अङ्गाङ्गिभावः निर्णीयते। काम्येष्टि इति नाम इष्टिप्रकरणस्य, काम्येष्टि याज्यानुवाक्यकाण्डम् इति मन्त्रभागस्य नाम। अतः तस्य तस्य मन्त्रस्य तत्तत् काम्येष्टि प्रति अङ्गत्वम् इति निर्णयः क्रियते। विनियोगो नाम अङ्गत्वेन अन्वयः इति। एतावत्पर्यन्तं श्रुत्यादीनि अङ्गताबोधकानि षड्प्रमाणानि निरूपितानि। इतः परम् अङ्गताबोधकप्रमाणानां मध्ये विरोधः भवति। लिङ्गं पश्यामः चेत् अन्यस्य अङ्गम् इति ज्ञायते, श्रुतिं पश्यामः चेत् अन्यस्य अङ्गम् इति ज्ञायते। तदानीं किम् उपयुज्य अङ्गाङ्गिभावनिर्णयः कर्तव्यः इति इतः परं विचारः आरभ्यते। तद् श्वः पठामः। सूर्यनारायणं वन्दे देवी त्रिपुरसुन्दरी गुरून् अधिगतार्थांश्च निरन्तरमहं भजे।